ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 14 श्लोका 1। समनुस्मृत तावक समनुस्मृत तावक अंघ्रियुग्मः अंघ्रियुग्मः समनुस्मृत तावक समनुस्मृत तावक अंघ्रियुग्मः अंघ्रियुग्मः समनुस्मृत तावकांघ्रियुग्मः समनुस्मृत तावकांघ्रियुग्मः सह मनुः समनुः समनुः पंकजसंभव अंगजन्मा अंगजन्मा पंकजसंभव अंगजन्मा पंकजसंभव अंगजन्मा पंकजसंभवांगजन्मा पंकजसंभवांगजन्मा समनुः पंकजसंभवांगजन्मा समनुः पंकजसंभवांगजन्मा समनुस्मृत तावकांघ्रियुग्मः समनुस्मृत तावकांघ्रियुग्मः समनुः पंकजसंभवांगजन्मा समनुस्मृत तावकांघ्रियुग्मः समनुः पंकजसंभवांगजन्मा निजम् अंतरम् अंतरायहीनम् निजमन्तरमन्तरायहीनम् चरितं ते कथयन् चरितं ते कथयन् सुखं निनाय चरितं ते कथयन् सुखं निनाय निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय समनुस्मृत तावकांघ्रियुग्मः समनुः पंकजसंभवांगजन्मा समनुस्मृत तावकांघ्रियुग्मः समनुः पंकजसंभवांगजन्मा निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय समनुस्मृत तावकांघ्रियुग्मः समनुः पंकजसंभवांगजन्मा निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय समनुस्मृत तावकांघ्रियुग्मः समनुः पंकजसंभवांगजन्मा निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय समनुस्मृत तावकांघ्रियुग्मः समनुः पंकजसंभवांगजन्मा निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय समनुस्मृत तावकांघ्रियुग्मः समनुः पंकजसंभवांगजन्मा निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय।